एवमाकारणं तेषां कर्तव्यं विनयेन च आगन्तुकानां सर्वेषां वासस्थानानि कल्पयेत्। तीर्थे वापि वने वापि गृहे वा श्रवणं मतं विशाला वसुधा यत्र कर्तव्यं तत्कथास्थलम्। शोधनं मार्जनं भूमे लेपनं धातुमण्डनं गृहोपस्करमुद्धृत्य गृहकोणे निवेशयेत्। अर्वाक्पञ्चाहतो यत्नात् आस्तीर्णानि प्रमेलयेत्। कर्तव्यो मण्डपः प्रोच्चये कदलीखण्डमण्डितः फलपुष्पदलैर्विश्वक् वितानेन विराजितः। चतुर्दिक्षुध्वजारोपो बहुसम्पद्विराजितः। ऊर्ध्वं सप्तैव लोकाश्च कल्पनीया सविस्तरम् तेषु विप्राविरक्ताश्च स्थापनीया प्रबुद्ध्य च। पूर्वं तेषामासनानि कर्तव्यानि यथोत्तरम् वक्तुश्चापि तदा दिव्यम् आसनम् परिकल्पयेत्। उदङ्मुखो भवेद्वक्ता श्रोता वै प्राङ्मुखस्तदा। प्राङ्मुखश्चिद् भवेद्वक्ता श्रोता चोदमुखस्तदा। अथवा पूर्वदिग्गेया पूज्य पूजक मध्यतः श्रोत्रेणां मागमे प्रोक्ता देशकालादिको विदैः विरक्तो वैष्णवो विप्रो वेदशास्त्र विशुद्धिकृत् दृष्टान्त कुशलो धीरो वक्ता कायोति निःस्पृहः। अनेक धर्म विभ्रान्ताः स्त्रैणा पाखण्डवादिनः शुकशास्त्र कथोच्चारे त्याज्यास्ते यदि पण्डिताः। वक्तु पार्श्वे सहायार्थम् अन्यः स्थाप्यस्त्यथा विदः। पण्डितः संशयिच्छेता लोकबोधन तत्परः। वक्त्रा क्षौरम् प्रकर्तव्यम् दिनादर्वाग्व्रताप्तये अरुणोदये सो निवर्त्य शौचम् स्नानम् समाचरेत्। नित्यम् सङ्क्षेपतः कृत्वा सन्ध्याद्यम् स्वम् प्रयत्नतः। कथा विघ्न विघाताय गणनाथम् प्रपूजयेत्। पितृन् सन्तर्प शुद्ध्यर्थम् प्रायश्चित्तम् समाचरेत्। मण्डलम् च प्रकर्तव्यम् तत्र स्थाप्यो हरिस्तथा। कृष्णमुद्दिश्य मन्त्रेण चरित पूजा विधिम् क्रमात् प्रदक्षिण नमस्कारान् पूजान्ते स्तुतिमाचरेत्। संसार सागरे मग्नम् दीनम् माम् करुणानिधे कर्म मोह गृहीताङ्गम् मामुद्धर्भवर्णवात्। श्रीमद्भागवतस्यापि ततः पूजा प्रयत्नतः। कर्तव्या विधिना प्रीत्या धूपदीप समन्विता ततस्तु श्रीफलम् धृत्वा नमस्कारम् समाचरेत्। स्तुतिः प्रसन्न चित्तेन कर्तव्या केवलम् तदा। श्रीमद्भागवताख्योऽयम् प्रत्यक्षः कृष्ण एव हि स्वीकृतोऽसि मया नाथ मुक्त्यर्थम् भव सागरे। मनोरथो मदीयोऽयम् सफलः सर्वथा त्वया निर्विघ्नेनैव कर्तव्यो दासोऽहम् तव केशवः। एवम् दीनवचः प्रोच्य वक्तारम् चाथ पूजयेत्। सम्भूष्य वस्त्रभूषाभि पूजान्ते तम् च संस्तवेत्। शुकरूप प्रबोधज्ञ सर्वशास्त्र विशारद एतत् कथा प्रकाशेन मदज्ञानम् विनाशय। तदग्रे नियम पश्चात् कर्तव्य श्रेयसे मुदा सप्तरात्रम् यथाशक्त्या धारणीयस्त एव हि। वर्णम् पञ्च विप्राणाम् कथा भंग निवृत्तये कर्तव्यम् तिर्हरिर्जाप्यम् द्वादशाक्षर विद्यया। ब्राह्मणान् वैष्णवाश्चान्यान् तथा कीर्तनकारिणः नत्वा सम्पूज्य दत्ताज्ञः स्वयमासनमाविशेत्। लोकवित्तधनागार पुत्रचिन्ताव्युदस्य च कथाचित्त शुद्धमतिः सलभेत् फलमुत्तमम्। आसूर्योदयमारभ्य सार्धत्रिप्रहरान्तकम्
वाचने या कथा सम्यक् धीरकंठं सुधेमता। कथा विराम कर्तव्यौ मध्याह्ने घटिकाद्वयम् तत्कथा मनुकार्यं वै कीर्तनं वैष्णवे तदा। मलमूत्रजयार्थं हि लघ्वाहारः सुखावहः हविष्याह्ने न कर्तव्यौ ह्येकवारं कथार्थिना। उपोष्य सप्तरात्रं वै शक्तिश्चेच्छृणुयात् तदा। घृतपानं पयःपानं कृत्वा वै शृणुयात् सुखम्। फलाहारेण वा भाव्यम् एकभुक्तेन वा पुनः सुखसाध्यं भवेद्यत् कर्तव्यं श्रवणाय तत्। भोजनं तु वरं मन्ये कथाश्रवणकारकम्। नोपवासो वरः प्रोक्तः कथा विघ्नकरो यदि। सप्ताहव्रतिनां पुंसां नियमाच्छृणु नारद। विष्णुदीक्षाविहीनानां नाधिकारः कथाश्रवे। ब्रह्मचर्यमदसुप्तिः पत्रावल्यां च भोजनम्। कथा समाप्तो भुक्तिं च कुर्यान्नित्यं कथाव्रते। द्विदलं मधुतैलं च गरिष्ठान्नं तथैव च। भावदुष्टं पर्युषितं जह्यान्नित्यं कथाव्रते। कामं क्रोधं मदं मानं मत्सरं लोभमेव च। दम्भं मोहं तथा द्वेषं दूरयेच्च कथाव्रते। वेदवैष्णवविप्राणां गुरुगोव्रतिनां तथा। स्त्रीराजमहतां निन्दां वर्जयेद्य कथाव्रते। रजस्वलान्त्यजमलेच्छ पतितव्रात्यकैस्तथा। द्विजवेदबाह्यैश्च नवदिद्य कथाव्रते। सत्यं शौचं दयां मौनम् आर्जवं विनयं तथा। उदारमानसं तद्वत् एवं कुर्यात् कथाव्रते। दरिद्रश्च क्षयी रोगी निर्भाग्यपापकर्मवान् अनपत्य मोक्षकामः शृणुयाच्च कथामिमाम्। अपुष्पाकाकवन्ध्या च वन्ध्याया च मृतार्भका। त्रवद्गर्भ्या च या नारे तया श्राव्या प्रयत्नतः। एतेषु विदिना श्रावे तदक्षयतरं भवेत्। अत्युत्तमा कथा दिव्या कोटियज्ञफलप्रदा। एवं कृत्वा व्रतविधे उद्यापनमथाचरेत्। जन्माष्टमे व्रतमिव कर्तव्यं फलकाङ्क्षिभिः। अकिञ्चनेषु भक्तेषु प्रायो नोद्यापनाग्रहः। श्रवणेनैव पूतास्ते निष्कामा वैष्णवा यतः। एवं न गाह यज्ञेऽस्मिन् समाप्ते श्रोतृभिस्तदा। पुस्तकस्य च वक्तुश्च पूजा कार्यातिभक्तितः। प्रसाद तुलसी माला श्रोतृभ्यश्चाथ दीयताम्। मृदङ्गता ललितं कर्तव्यं कीर्तनं ततः। जय शब्दं नमः शब्दं शङ्ख शब्दं च कारयेत्। विप्रेभ्यो याचकेभ्यश्च वित्तमन्नं च दीयताम्। विरक्तश्चेद् भवेत् श्रोता गीता वाच्या परेहने। गृहस्थश्चेत्तदा होमः कर्तव्यः कर्म शान्तये। प्रतिश्लोकं तु जुहुयात् विधिना दशमस्य च। पायसं मधुसर्पिश्च तिलान्नादिकसंयुतम्। अथवा हवनं कुर्यात् गायत्र्या सुसमाहितः। तन्मयत्वात् पुराणस्य परमस्य च तत्त्वतः। होमाशक्तौ बुधो होम्यं दद्या तत्फलसिद्धये। नानाच्छिद्रनिरोधार्थं न्यूनताधिकतानयोः। दोषयो प्रशमार्थं च पठेन्नाम सहस्रकम्। तेन स्यात् सफलं सर्वं नास्त्यस्मादधिकं यतः। द्वादश ब्राह्मणान् पश्चात् भोजयेन्मधुपायसैः। दद्यात् सुवर्णं धेनुं च व्रतपूर्णत्वहेतवे। शक्तौ फलत्रयमितं स्वर्णसिंहं विधाय च। तत्रास्य पुस्तकं स्थाप्य लिखितं ललिताक्षरम्।